हो हो. घ्या ताई. हो, जय श्रीकृष्ण दादा. जय श्रीकृष्ण. ओम विश्वं विष्णुरषट्कारो भूत भवत्प्रभुः भूतक्रूद भूतभुद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्यय पुरुष साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान् केशव पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निधरव्ययः संभवो भावनो भर्ता प्रभुरीश्वरः स्वयंभुशम्भुरादित्य पुष्कराक्षो महासुनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोऽमर प्रभुः विश्वकर्मा मनुस्वष्टा सविष्ठस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतस्त्रिककुब्धामं पवित्रं मङ्गलं परम ईशान प्राण प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईशो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्यालप्तयः सर्वदर्शन अजः सर्वेश्वर सिद्धः सिद्धिः सर्वादितः वृषाकपिर्मेधात्मा सर्वयोग विनिसृतः वसुरोसुम्ना सत्यः समात्मा समितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिःशुचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वसर्वविद्भानुर्विक्षसेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दष्टचतुर्भुजः भ्राजनिष्णुर्भोजनं भोक्ता सहिष्णु जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामन प्रांशुर अमोघ शुचिरुर्जितः अतीन्द्र संग्रह सर्गो धृतात्मा यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश वपुः श्रीमान अमेयात्मा महादृक् महेश्वासो महीभर्ता श्रीनिवास सतांगतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदांपतिः मरीचिर्धर्मणो हंस सुपर्णो भुजगोत्तमः हिरण्यनाभ सूतपा पद्मनाभ प्रजापतिः अमृत्युः सर्वदक्षिणः संधाता सन्निमान स्थिरः अजो दुर्मशन शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषस्त्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अहस्सवर्तको वह्निर् अनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्ययो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च वियुक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः ओजस्तेजो दुधिधर प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृताशुद्भो भानुशशबिन्दुसुरेश्वरः औषधे जगतस्सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवन पावनो नलः कामः कामकृत्तान्तः काम कामप्रद प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अध्यक्षो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महिर्धरः। अच्युत प्रच्युत प्राण प्राणदो वासवानुजः अपानिधिर्दिष्टानम् अप्रमत्त प्रतिष्ठितः। स्कंद स्कंदधरो धूर्यो वरदो वायुवाहनः वासुदेव बृहद्भानुर् आदिदेव पुरंदरः। अशोकस्थानस्तारशूरशौरी जनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिभेक्षणः। पद्मनाभोरविन्दाक्ष पद्मगर्भ शरीरभृत् महर्षिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलशर्वो भीमः समयज्ञो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरसहः महीधरो महाभागो वेगवानमिताशनः। उद्भवः क्षोभ्णो देव श्रीगर्भ परमेश्वरः कर्णं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परधिर्परमस्पष्ट तुष्ट पुष्ट शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुंठ पुरुष प्राण प्राणद प्रणव पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः। ऋतुसुदर्शन काल परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तार स्थावर स्थाणु प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्तविष्टो भूर्धर्मयूपो महामुखः नक्षत्रनेमिर्नक्षत्री क्षमक्षामः समीहनः। यज्ञयुज्यो महेजश्च क्रतुस्सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रत सुमुख सूक्ष्म सुघोष सुखद सुहृत् मनोहरोजित क्रोधो वीरबाहुर्विदारणः। स्वाप्न स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः। धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता संसांशुर्विधाता कृतलक्षणः। गभस्ति नेमि सत्त्वस्तः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः। सोमभो मृतपः सोम पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दाशारं सातुतां पतिः। जियो विनिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिर्नन्तात्मा महोदधिशयोऽन्तकः। अजो महारस्वाभाव्यो जिता मित्र प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत्। महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्योगभिरो गहनो गुप्तश्चक्रगदाधरः। वेदस्वाङ्गोजित कृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः। भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः। सुधन्वाखण्ड परशुर्दारुणो दविनप्रदः दिवि स्पृक् सर्वदग्व्यासो वाचस्पतिरयो निजः। त्रिसामा सामगसाम निर्वाणं भेषजं भिषक् संन्यासकृच्छ्रमः शान्तो निष्ठा शान्तिपरायणम्। शुभांगशान्तिदसृष्टा कुमुदकुलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ती निवृत्तात्मा संक्षिप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बुरः। श्रीधश्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमाल्लोकत्रयाश्रयः। स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कृति छिन्न संशयः। उदीर्ण सर्वतच्चक्षुर् अनिश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः। अर्चमानचित कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरत प्रद्युम्नो मितविक्रमः। कालनेमिन्यः वीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिः हरिः। कामदेव कामपालक कामी कान्तकृतागमः अनिर्देशवपुर्विष्णु वीरो नन्तो धनञ्जयः। ब्राह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यपूर्णकीर्तिर्नामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुरसुम्ना हविः। सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासस्य मनः। भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दप्तो दुर्धरोऽथापराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः। एकोनैकसवक्किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनागदी वीरः विस्मशून्यो घृताशिरश्चलश्चलः। अमानी मानदो मान्यो लोकस्वामी च लोकधृक् सुमेधा मेधजो धन्यस्तत्तमेधाधराधरः। तेजोरसो दुतिधरः सर्वशत्रुमृताम्बुरः प्रग्रहो निग्रहो वैग्रहो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। निवृत्तात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः। शुभांगो लोकसारङ्गस्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववादीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुरतः सिद्धः शत्रुजित् शत्रुदापनः न्यग्रोधो दुम्रोऽश्वत्थश्चाणूरान्ध्रनिषूदनः। सहस्राक्षी सप्तजिह्वः सप्तयदा सप्तवाहनः अमूर्तिर्नगोचिन्तो भयकृद्भयनाशनः। अणुबृहत्कृशस्थूलो गुणभिर्निर्गुणो महान् अधृतस्वधृतस्वास्थ्य प्राग्वंशो वंशवर्धनः। भारभूतत्कथितो योगी योगीशः सर्वकामदः आश्रमक्षमणक्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायर्होर्ह प्रियकृत् प्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुद्भुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हूतबुद्भोक्ता सुखदो नैकजोग्रजः अनिर्भिन्नः सदामर्षि लोकाधिष्ठानमद्भुतः। सनातनतमः कपिलः कपिलप्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रकुण्डली चक्री विक्रमोजितशासनः शब्दादिकशब्दसः शिशिरशर्वरीकरः। अक्रूरपेशलो दक्षो दक्षिणक्षम्णामुरः बुद्धोत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षसन्तो जीवनपर्यवस्थितः। अनन्तरूपोऽनन्तश्रीजितमन्युर्भयापहः चतुरस्त्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्म जन्मादिर्भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहास प्रजागरः ऊर्ध्वगसत्पथाचार प्राणद प्रणवपणः। प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविद एकात्मा जन्म मृत्युजरातिगः। भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृद्यज्ञकृद्यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञन्तकृज्ञजगीयम अन्नमन्नाद एव च। आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदन सृष्टा कृष्य पापनाशनः। शंखब्रह्मनंदकी चक्री शारंग धन्वा गदाधरः रथांगपानक्षोभ्य सर्वप्रहणायुधः। शंखब्रह्मनंदकी चक्री शारंग धन्वा गदाधरः रथांगपानक्षोभ्य सर्वप्रहणायुधः सर्वप्रहणायुध ओम नम इति। जय श्री कृष्ण दादा। जय श्री कृष्ण ताई। डॉक्टर सेजल ताई मोदी। घ्या ताई। हा, सुरू करा ताई। ओम विश्वं विष्णुर्वषट्कारो भूतभव्यभवत् प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधान पुरुषेश्वरः नारसिंह श्रीमान् केशव पुरुषोत्तमः सर्वः सर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभुः शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मंगलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्यः समात्मा समित्तः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिशृचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्षेणो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्द्रंष्टश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयो निपुनर्वसुः उपेन्द्रो वामनप्रांशुर् शुचिरूर्जितः अतीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महाद्रिदुक् महेश्वासो महीभर्ता श्रीनिवासः सतांगतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभ प्रजापतिः। अमृत्युः सर्वदृक्सिंहः संधाता संधिमान् स्थिरः। अजो दुर्मर्षणशास्ता विश्रुतात्मा सुरारिः। गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः। निमिषो निमिषश्रग्वी वाचस्पतिरुदारधीः। अग्रणीर्ग्रामणि श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अहत् संवर्तको वह्निर् अनिलो धरणीधरः। सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुग् विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असंख्येयो प्रमेयात्मा विशिष्टशिष्टकृच्छुचिः। सिद्धार्थ सिद्ध संकल्पः सिद्धिदः सिद्धिसाधनः। वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः। सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः क्षिपिविष्टप्रकाशनः। ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः। रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृतांशुद्भवो भानुः सुरेश्वरः। औषधै जगतः सेतुः सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथ पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृत्युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित्। इष्टो विशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतप्रथितप्राण प्राणदो वासवानुजः। अपान्निधिरधिष्ठानम् अप्रमत्तप्रतिष्ठितः। स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुर् पुरन्दरः। अशोकस्तारणस्तारः अनुकूलसतावर्त पद्मी पद्मनिभीक्षणः। पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरभृत्। महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षण लक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह। महीधरो महाभागो वेगवानमिताशनः। उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः। परर्दिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठः पुरुषः प्राण प्राणदः प्रणवः पृथुः। हिरण्यगर्भः व्याप्तो वायुरधोक्षजः। ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम्। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्थविष्ठो भूर्धर्मयूपो महामखः। नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः। यज्ञ इज्यो महेज्यश्च क्रतुः सताङ्गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत्। मनोहरो जितक्रोधो वीरबाहुर्विदारणः। स्वापनः स्ववसो व्यापी नैकात्मा नैककर्मकृत्। वत्सरो वत्सलो वत्सी रत्नगर्भोधनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूत भृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोम पुरुजित् पुरुषोत्तमः विनयो जय सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हस्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेद्यस्वाङ्गोजितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दारुणो द्रविणप्रदः दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिशामा सामगस्साम निर्वाणं भेषजं विषक् सन्न्यासकुच्छमशान्तो निष्ठा शान्तिपरायणं शुभाङ्गशान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपतिः श्रीमतां वरः श्रीदश्रीशश्रीनिवास श्रीनिधिः श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दी ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्चक्षुर् अनीशः शाश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एकोनैकसवक्किं यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो। माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरहा विषमशून्यो घृतासीरचलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्य सत्यमेधादरादरः। तेजो वृषो द्युतिधरः सर्वशस्त्रभृतां वरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा। शुभाङ्गो लोकसारङ्गस्तुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजशनशृङ्गी जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महारुदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः। अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजित् शत्रुतापनः। न्यग्रोधो दुम्बरो स्वस्थः चाणूरान्ध्रनिषूदनः। सहस्राचिः सप्तजिह्वः सप्तैधाः सप्तवाहनः। अमूर्तिर्नगो चिन्त्यो भयकृत् भयनाशनः। अणुर्बृहत् पुरुषस्थूलो गुणभृन्निर्गुणो महान्। अधृतस्वधृतस्वास्य प्राङ्वंशो वंशवर्धनः। भारभृत्कथितो योगी योगीशः सर्वकामदः। आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः। अभिप्राय प्रियारोह प्रियकृत् प्रीतिवर्धनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः। रविर्विरोचनः सूर्यः सविता रविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्वीणः सदामर्षि लोकाधिष्ठानमद्भुतः। सनात् सनातनतमः कपिलः कपिरप्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः। शब्दातिगः शब्दसः शिशिरः शर्वरीकरः। अक्रूरपेशलो दक्षो दक्षिणक्षमिणां वरः। विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनपर्यवस्थितः। अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः। चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः। जननो जनजन्मादिर्भीमो भीमपराक्रमः। आधारनिलयो धाता पुष्पहासप्रजागरः। ऊर्ध्वगः सत्पथाचार प्राणदः प्रणवपणः। प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः। भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृक् यज्ञकृत् यज्ञि यज्ञभुक् यज्ञसाधनः। यज्ञान्तकृत् यज्ञगुह्यम् अन्नमन्नाद एव च। आत्मयोनिस्वयं जातो वैखानः सामगायनः। देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः। शङ्खभृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। शङ्खभृनन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नमः इति। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं। य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम्। भक्तिमानः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलै ज्ञातिप्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः। दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते। इमं स्तवमधीयानः श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृत्पुण्यानां भक्तानां पुरुषोत्तमे। द्योश्चन्द्रार्कनक्षत्रा खन्दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विद्रुतानि महात्मनः। ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनो बुद्धिः सत्त्वं तेजो बलं द्युतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानामाचार प्रथमं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमे चेदै जगन्नारायणोद्भवम्। योगो ज्ञानं तथा सांख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वे जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः। इमं स्तवं भगवत्।